सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। रामरमणः आबाल्यात् परोपकारी सेवाभावतत्परः च। तस्य माता कनकसुन्दरी भगवतः जगन्नाथस्य भक्ता। सा सदा पुत्रं बोधयति स्म। दुःखग्रस्तानां साहाय्यं यदि क्रियेत तर्हि भगवान् सन्तुष्टः भवेत् इति। सा प्रतिदिनं निर्धनेभ्यः भोजनं दत्त्वा एव स्वयं भोजनं करोति स्म। कदाचित् रामरमणः भगवतः जगन्नाथस्य दर्शनं प्राप्य गृहं प्रति गच्छन् आसीत्। तदवसरे कश्चन वृद्धः शिरोभ्रमणं प्राप्य मार्गे एव अपतत्। एतद् दृष्टवतः रामरमणस्य मनः नितरां खिन्नं जातम्। सः वृद्धम् उपसर्प्य वस्त्रेण वीजनं कृतवान्। वृद्धः यदा नेत्रे उन्मीलितवान् तदा रामरमणः तस्मै पानाय जलं दत्तवान्। वृद्धस्य पार्श्वे तदीयवस्तूनां बन्धः पतितः आसीत्। तं स्वशिरसि संस्थाप्य वृद्धेन सह प्रस्थितं तेन। तदा वृद्धः अवदत्, किम् एतत् क्रियते भवता महोदय? अहं तु निम्नजातीयः, भवान् च उच्चकुलीयः। भवता मम वस्तूनि न वोढव्यानि। एतद् उचितं न इति। तत् श्रुत्वा रामरमणः अवदत्, भगवतः दृष्ट्या सर्वे समानाः, अतः उच्चनीचभावस्य न कोऽपि अर्थः। भवान् तु वृद्धः, वृद्धस्य भवतः सेवा मम कर्तव्यम्। अत्र जातिप्रश्नः न उद्भवेतेव। तावता कनकसुन्दरी तत्र आगता। पुत्रस्य साहाय्यप्रवृत्तिं दृष्ट्वा सा नितरां सन्तुष्टा। पुत्रम् आशिषा अनुगृह्णाति सा अवदत्, वत्सा, त्वया वृद्धस्य सेवायां प्रवृत्तिः दर्शिता। एतादृशी प्रवृत्तिः सदा भवतु त्वयि, तदा अवश्यमेव त्वया भगवतः कृपापात्रता प्राप्स्यते एव। अम्बा, तव अपेक्षा एव आदेशः मम, अतः परोपकारादिषु कदापि उपेक्षं न प्रदर्शयाम्यहम् इति अवदत् रामरमणः। अग्रे अयमेव रामरमणदासत्वेन ख्यातिं प्राप्तवान्। समग्रे अपि उत्कलराज्ये तस्य नाम ख्यातम् अभवत्।